अपसर्पन्तु अस्मात् शिवाग्नया ॐ नमस्ते अमृत सम्भूते बलवीर्यं विवर्धनि आयुर्मिधेहि पापान् मित्राहि दुरतः ॐ नमस्ते अमृत सम्भूते बलवीर्यं विवर्धनि आयुर्मिधेहि पापान् मित्राहि दुरतः ॐ नमस्ते अमृत सम्भूते बलवीर्यं विवर्धनि आयुर्मिधेहि पापान् मित्राहि दुरतः ॐ या औषधि पूर्वाध्याता देवेभ्य स्त्रियुगं पुरा मनेनो बभृणामहं सतं धामानि सप्तश्च सतं वो अम्ब धामानि सहस्रमुरुहः अघासत्क्रत्वो यूयम् इमं मे अगदं कृत ओषधीरिति मातरः तद्वो देवी रूपब्रुवे सनेयं गां वास आत्मानं तव पुरुष अस्वस्थेवो निसदनं परणेवो वसति कृता गोभाजम् इति किलासत् यत सनवथ पुरुष यत्र औषधि समग्मत राजन् समिता विव विप्रस उच्यते विषग् रक्षोऽहमिव चातन अस्वावतिं सोमावतिम् ऊर्जयन्तीम् उदोधसम् आवित्ति सर्वा औषधीरस्मा
हरिष्ठताये उत्सुष्मान् औषधीनां गावो गोष्ठादिवेदते धनं सनिष्यन्ति नाम आत्मानं तव पुरुष अस्वस्थेवो निषदनं पर्णे वो वसति स्कृता गोभाजम् इति किला सत् यत सनवथ पुरुष इस्कृतीनाम्बो माताथो यूयं थनिष्कृताः शिराः पतत्रीणि सन् यदा मयति निष्कृताः अतिविश्वाः परिष्टाः तेन इव व्रजमं क्रमुः प्राच्युच्यौ यत्किञ्च तन्वोरपः यदि मा वाजयन्नम् औषधं हस्त आदधि आत्मा यक्ष्मस्य नश्यति पुरा जीवगृभो यथा यत्रौषधि प्रसर्पथा अङ्गम् अङ्गं परुस्परु ततो यक्ष्मं बिबादध्वम् उग्रो मध्यमशिरिव साकं यक्ष्म प्रपत चासेण कीकिदिविना साकं वातस्य द्राज्या साकं नस्य निहाकया अन्याम्बो अन्याम् अवतु अन्याम् अन्यस्य उपावताः ताः सर्वाः संविदाना इदं मे प्रावतावच या फलिनी या अफला अपुष्पा या च पुष्पिणी बृहस्पतिप्रसुस्ता तानो मुञ्चन्त्वं हंसाः मुञ्चन्तु मासपथ्यादथो वरुण्यादुत यथो यमस्य पर्विषात् सर्वस्माद्देव किल्विषात् अवपतन्तीरवदन्दिव औषधयस्परि यं जीवम् अश्नमावहि न सरिष्यति पुरुष या औषधि सोमिराग्नि बहविसद्विचक्षणां तासां स्युत्तमारं कामाय संरदे या औषधि सोमिराग्नि विष्ठिता पृथिवी मनु बृहस्पति प्रसुस्ता अस्ति संदत वीर्यं मा वोरिषत्खनिता यस्मे च खनामि वः द्विपचतुष्पत् सर्वम् अस्तु अनातुरा याश्चेदमुपसृण्वन्ति याश्च दूरं परागता ताः सर्वाः संविदाना इदं मे प्रावतावचः औषधयः संवदन्ते सोमेन सह राज्ञा
यस्ते कृणोतु राजन् तं पारयामसि त्वम् उत्तमास्यौषधे तव वृक्षा उपस्तय उपस्तरिस्तु सो अस्माकं यो अस्माम् अभिदास्यति।